अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यथः उदासीनो गतव्यथः उदासीनो गतव्यथः उदासीनो गतव्यथः अनपेक्षः शुचिर्दक्षः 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 उदासीनो गतव्यथः सर्वारम्भ परित्यागी सर्वारम्भ परित्यागी सर्वारम्भ परित्यागी सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः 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 सर्वारम्भ परित्यागी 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 यो मद्भक्तः स मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः।